हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः त्वां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवीर्जुषताम् कांसस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रिया चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् आं पद्मिनीमें शरणमहं प्रपद्ये लक्ष्मी मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायां करायाश्च वाक्या लक्ष्मीः उपैतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यः भातिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणीं ईश्वरेकं सर्वभूतानां तामिहोपक्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि वसूनां रूपमन्नस्य मयश्री त्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे देवीं मातरं श्रियं वासय मे कुले आर्द्रां यः करिणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं शौर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदा स्वान् विन्देयं पुरुषानः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व सृजै जातसृज आनिर्याय सृजं वयो जरितृभ्यो दधातु श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यस्वमितामिदद्योने सृज एवैनं तच्छृजामा दधाति सन्ततमृचा वषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवत्सः पितॄणां
श्रात्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूतरी वदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यजी महाधरणे महाव्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिनी सुरसित इह वायुमती जलशयने श्रियन्धाराया सत्यन्धो परिमेदिनी स्वपरिधत्तङ्गाया मनोता बृहस्पतिर्मातरिस्वतवायुः सन्धुवानावाता अभिनो गृह्णन्तु स्तम्भ दिवाधरण पृथिव्या अस्येषाना जगतो विष्णुपत्नी तन्नो मित्रः संवरुणः शर्णो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः शर्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु भक्तारमवतो अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः सन्नो मित्रः संवरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश प्रथमवादिश सत्यमवादिश कर्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचे याचोदिताय याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृत मन्त्रपतयः परान्माहमृषीन् मन्त्रकृत मन्त्रपतीन् परादां वैश्वदेवी वाचमुद्यासनं शिवामदस्ताञ्जुष्टा देवेभ्यः प्रतिष्ठाया प्रतिष्ठः स भूयात् योऽस्मान् द्वेष्टियं च वयं द्वेष्मः आवातवाहि भेषजं विवातवाहि यत्रपः भगं हि विश्वभेषजो देवानां दूतहीयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः लक्षं मे अन्य आवातु परान्यो वातु यत्रपः यदतो वातते गृहे मृतस्य निधिरिहितः ततो नो देहि देवते ततो नो देहि भेषज
ततो न मह आवह वात आवातु भेषज मयो भर्न हृदय प्रण आयोगं सितारिषते इन्द्रस्य गृहसितं त्वा प्रपद्ये स गुस्सा स्वाहा आहयन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः स्वः प्रपद्ये वायुं प्रपद्ये नार्ता देवतां प्रपद्ये स्मानमाखनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् अमुर्वन्तरं बृहदग्नयः पर्वताश्च यजावातः स्वस्त्या स्वस्ति मान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानौ मृत्युर्मापातं प्राणापानौ मामाहासेष्ठं मयि मेधा मयि प्रजा मयि यज्ञस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु युभिरक्तभिः परिपादमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रवरुण मामहन्तामदितिश्चिन्धु पृथिवी उतद्यौः यानश्चित्र भवतोति सदा वृधः सखा कया सचिट्ठजावृता स्त्वा सत्यो मदानाम् मगंहिष्ठमत्सदन्धसः दृढाचिदारुजेवार्मे अस्तु शान्तिः तयाहगं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः येह श्रीश्च क्रीश्च धृतिश्च तपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि तिष्ठन्तमनो तिष्ठन्तु मामागश्रीश्चानि सर्वमायुरयाणि आभिर्गीर्भिर्यदत नमो नमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महिघो प्रारुजाजिभोजिष्ठभाज अधते श्यामा ब्रह्म प्रावादिष्पदम् शीक्षां याख्या श्यामः वर्णस्वरः मात्राबलम् सामसन्तानः इत्युक्तशिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसा अथा तस्य गुंहिताय
उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् महासंहिता इत्याचक्षते अथाधिलोकम् पृथिवीर्वरूपम् गौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यपूर्वरूपम् अन्ते वास्त्युत्तररूपम् विद्यासन्धिः प्रवचनकं सन्धानम् इत्यधिविद्यम् अथाधिप्रजम् पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननकं सन्धानम् इत्यधिप्रजा अथाध्यात्मम् धराहनपूर्वरूपम् उत्तराहणरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासंहिताः य एवमेता महासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यच्छन्दसा मृषभो विश्वरूपः छन्दोभ्याध्यमृतात् सम्बभूव तमेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयास शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः सुतं मे गोपाय वहन्ति वितन्वाना कुर्वाणाचिरमात्मनः सागंसि मम गावश्च अन्नपाने च सर्वदा मे श्रियमावह लोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सा निस्वाहा श्रेयानि वस्य सोऽसानि स्वाहा सन्त्वा भगप्रविशा निस्वाहा मा भगप्रविश स्वाहा तस्मिन् सहस्रशाखे भगाहं त्वयि मृजे स्वाहा यथापः प्रवतायन्ति यथा मासाहर्जरा एवं मां ब्रह्मचारिणः धातरायन्तु सर्वदा स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्य स्वाहा भूर्भुवः सुवरिदिवा एतास्तिस्रो व्याहृदयः तासामुहस्मैतां चतुर्थी महाजमस्य प्रवेदयते सः इति तद्ब्रह्मा स आत्मा अन्यन्या देवताः भूरिति वा अयं लोकः भव इत्यन्तरिक्ष सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा
अग्निः भुव इति वायुः भुवरित्यादित्यः मह इति चन्द्रमाः तमसा वाव सर्वाणि ज्योतिर्गंसि महीयन्ते भूरिति वारिचः भव इति सामानि सुवरिति यजोगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः भूरिदिव्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते तावा एताश्चतस्रश्चतुर्धा सहस्रश्चतस्रो व्याहृदयः कायो वेदा वेद ब्रह्मा सर्वेऽस्मै देवा बलिमा वहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोक्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ भूरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा अध्यात्मप्राणारामं मन आनन्द शान्तिसमृद्धममृतम् इति प्राचीनयोग्यपास्वा पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपकोषधयो वनस्पतय आकाश आत्मा नित्यधिभूत अथाध्यात्मा प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्वक् चर्ममागं सज्ञस्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचत् पाङ्क्तं वा इदगं सर्वम् पाङ्क्तेनैव पाङ्क्तस्पृणोतीति त्वमिति ब्रह्मा त्वमितीदगं सर्वम् त्वमित्येतदनुकृतिः स्म वा अप्यश्रावये श्रावयन्ते त्वमिति सामानि गायन्ति ओगं स्वामिति शस्त्राणि सगंसन्ति त्वमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति त्वमिति ब्रह्मा प्रसौति त्वमित्यग्निहोत्रमनुजानाति त्वमिति ब्राह्मण प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानिति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय
प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तप नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नागोमौद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि प्रवीणगुंसवर्चस मेधा अमृतोक्षितः इति त्रिशङ्गर्वेदानुवचन वेदमनोच्याचार्यान् देवासिनमनुशास्ति सत्यं वद धर्मञ्चरा स्वाध्यायान्मा प्रमदः आचार्याय प्रियन्धनमाहृत्य प्रजातन्तं मा व्यवच्छेत्सि सत्यान्न प्रमतितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमतितव्यम् भूत्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमतितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि न इतराणि अन्यस्माकं सुचरितानि तानि त्वयोपास्यानि इतराणि ते के चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देय श्रिया देयम् प्रिया देय भिया देयम् संविदा देय अथ गतिते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः मोक्षधर्मकामाः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः मोक्षधर्मकामाः यथा ते तेषु वर्तेरन् तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् तदनुशासन एवमुपासितव्यम् एवमुचैतदुपास्य सन्नो मित्रः संवरुणः नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिश गतमवादिश सत्यमवादिश तन्मामावीत् भक्तारमावीत् आवीन्मा आवीत् भक्तारम् ॐ शान्तिः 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 सहनाववतु सहनौ भुनक्तु करवावहै तेजस्विनावधीतमस्तु तिः ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यम्
ज्ञानमनन्तं ब्रह्मा यो वेद निहितं गुहायां परमे व्योमन् सुस्तुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अभ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषन्नरसमयः तस्येदमेव शिरः अयम् दक्षिणः पक्षः उत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजा प्रजायन्ते याः काश्च पृथिवीगश्रुताः अथ अन्नेनैव जीवन्ति अथैनदपि यञ्चन्ततः अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते भूतानि जायन्ते जाताहन्यन्नेन वर्धन्ते पद्यतेऽत्ति च भूतानि तस्मादन्नन्तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्यान्तर आत्मा प्राणमयः येनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य प्राण एव शिरः यानो दक्षिणः पक्षः उत्तरपक्षः आकाश आत्मा पृथिवीपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणन्देव अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणम् ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् प्राणमयात् अन्योन्तर आत्मा मनोमयः येनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य यजुरेव शिरः दक्षिणपक्षः मोत्तरपक्षः आदेश आत्मा सर्वाङ्गिरसपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् अभिवेदि कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्यन्तर आत्मा विज्ञानमयः येनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता
अन्वयम् पुरुषविधः तस्य श्रद्धैव शिरः ऋतम् दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा पुच्छम् प्रतिष्ठा तदप्येष श्लोक भवति ज्ञानै यज्ञम् तनुते कर्माणि तनुतेऽपि च ज्ञानम् देवाः सर्वे ब्रह्मज्येष्ठमुपासते ज्ञानम् ब्रह्म चेद्वेद तस्माच्छेन्नः प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् विज्ञानमयात् अन्यन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधः अन्वयम् पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्मबुच्छम् प्रतिष्ठा तदप्येष श्लोक भवति असन्नेव स भवति तद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततो विदुरिति अस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो न प्रश्नाः उता विद्वानमल्लोकम् प्रेत्य कश्चन गच्छति आहो विद्वानमल्लोकम् प्रेत्य कश्चित् समश्नुता स्वकामयता अहस्याम् प्रजायेति तदपोतप्यता तपस्तत्त्वा इदगुं सत्त्वमसृजता यदिदम् किञ्च तच्छृष्ट्वा देवानुप्राविशते तदनुप्रविश्य सत्यच्च भवते निरुक्तम् च निरुक्तम् च निलयनम् च निलयनम् च विज्ञानम् च विज्ञानम् च सत्यम् च नृतम् च सत्यमभवत् यदिदम् किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोक भवति असद्वा इदमग्रासीत् ततो वै सदजायत आत्मानज्ञ स्वयं कुरुत तस्मात् तत्सुकृतमुच्यत इति सुकृत रसो वैषः वायं लब्ध्वानन्दे भवति गोक्येवान्यार्कः प्राण्यात् यदेष आकाश आनन्द न स्यात् एष क्येवानन्दयाति यदा क्येवैष एतस्मिन् दृश्येनात्मे निरुक्ते निलयने भयम् प्रतिष्ठाम् विन्दते अथ स्वभयम् कतो भवति यदा क्येवैष एतस्मिन्नुदरमन्तरम् कुरुते अथ तस्य भयम् भवति तत्त्वेव भयम् विदुषो मन्वानस्य तदप्येष श्लोक भवति भीषास्माद्वादः भवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति नन्दस्य मीमागं सा भवति युवा स्यात् साधु युवा ध्यायकाः आशिष्ठ दृढिष्ठ बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् एको मानुष आनन्दः ये ये शतं मानुषा आनन्दाः एको मनुष्य गन्धर्वाणामानन्दः श्रोत्रियश्च च कामः तस्य ये सदं मनुष्य
देवस्य गन्धर्वाणामानन्दाः तदेको देवगन्धर्वाणामानन्दः श्रेयस्य च कामः तस्य ते शतं देवगन्धर्वाणामानन्दाः एकपितॄणां चिरलोकलोकानामानन्दः श्रोत्रियश्च च कामः तस्य ये सदं पितॄणां चिरलोकलोकानामानन्दाः तदेक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते शतमाजानजानान् देवानामानन्दाः देवानामानन्दः ये कर्मणा देवानपि गन्ति श्रोत्रियस्य क्षते सर्वैवारुणिः वरुणं पितरमुपससारा देहि भगवो ब्रह्मेति तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तकोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व ब्रह्मेति ततपोदप्यता तपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तदंहोवाच तपसा ब्रह्म विजिज्ञासस्व ब्रह्मेति ततपोदप्यता तपस्तप्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय एव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति ब्रह्मोवाच तपसा ब्रह्म विजिज्ञासस्व ब्रह्मेति ततपोदप्यता तपस्तप्त्वा मनो ब्रह्मेति व्यजानात् मनसोऽप्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय तदेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगंहोवाच तपसा ब्रह्म विजिज्ञासस्व ब्रह्मेति ततपोदप्यता तपस्तप्त्वा विज्ञानं ब्रह्मेति व्यजानात् ज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति ज्ञानं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय एव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति ब्रह्मोवाच तपसा ब्रह्म विजिज्ञासस्व ब्रह्मेति ततपोदप्यता तपस्तप्त्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्तीति शैषा भार्गवीवारुणी विद्या यो मन्प्रतिष्ठिता य एवं वेद प्रतिष्ठति नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या మేడం గంధము పూసే వేలె కమ్మని మీన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలె కమ్మని మీన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా
చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా సవరమేటికి నే జడియుని